श्रीमद् गीता सेक्शन में आपका स्वागत करते हैं। अतः सप्तमोऽध्यायः। श्रीभगवानुवाच मया सक्तः मनः पार्थ योगं युञ्जन् मदाश्रितः असंशयं समग्रं मां यतः यस्यासि तच्छृणुषु ज्ञानं देहं सर्वविज्ञानमिदं वक्ष्याम्यशेषतः यज्ञत्वा नेहं भूयो यज्ञातव्यमवशिष्यते मनुष्याणां च शास्त्रेषु कश्चित् ददति सिद्धये एतत्तामपि सिद्धानं कश्चिन्मां वेति तत्त्वतः। भूमिरापो नलो वायुः खं मनोः बुद्धिरेव च अहङ्कारं यतीयं मे भिन्नः प्रकृतिरष्टधा अपारेयामेतस्त्वन्यं प्रकृतिं विरुद्धि मे परां जीवभूता महाबाहो यदं धारते जगत् एतद्योनीतिः भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणः इव रसो अहमप्सु कौन्तेय प्रभास्मि शशिसूर्यः प्राणैव सर्ववेदेषु शब्दाख्ये पौरुषं नृषु पुण्यं गन्धा पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं च सर्वभूतेषु तपश्चास्मि तपस्वीषु बीजं मां सर्वभूतानां वृद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्मविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्तवेति तान् वृद्धि नत्वाहं तेषु मही त्रिभिर्गुणामयैर्भावैर्रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्य परमव्ययं दैवी होसा गुणमयी मम माया दुरत्ययः मामय्यो ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमः मायया बहतज्ञान आसुरं भावमाश्रितः चतुर्विद्या भजन्ते मां ये जनः प्रकृतिनोऽर्जुनः आर्तो जिज्ञासुरार्थिः ज्ञानी च भरतर्षभः एषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽत्यार्थमहं च स च मम प्रियः उदारः सर्वैवेते ज्ञानी त्वतमेव मे मतम् आश्रितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां च जन्मानामन्ते ज्ञानवान् मां प्रपद्यन्ते वासुदेव सर्वमितिः स महात्मा सुदुर्लभः कामैस्तैर्हृतज्ञाना प्रपद्यन्तेऽन्यदेवताः तं नियमास्ताय प्रकृत्याः नियता स्वीयः यो यं तनुं भक्ता श्रद्धयाञ्चित्तुमिच्छति तस्य जलं श्राद्धं मातामेव विधाम्यहं तया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मायैव विहितान् आन्तवन्तो बलं तेषां तद्भवत्याः पमेधसां देवान् देवयजो यान्ति मद्भक्तः यान्ति मामपि व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तो मामव्याय मनुत्तमां नाहं प्रकाशं सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययं वेदाहं समतीतानि स वर्तमानानि चार्जुनः भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां तत्त्वगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्युक्ताः यजन्ते मां दृढव्रतः जरः मरणविमोक्षाय मामाश्रित्य यदन्ति ये ते ब्रह्मा तद्विदु
कृष्णमद्यन्तं कर्म चाखिलं साधिभूताधिदेवानां मां साधियज्ञं च ये विदुः प्रियाणे कालेऽपि च मां ये ते विदुर्युक्तचेतसः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोत्सवः। कृष्णार्पणमस्तु। आत्मपुरुष के लिए जो पुरुष अद्भुत और दैवी के सहित तथा अधि यज्ञ के सहित सबका आत्मस्वरूप मुझे अंतर काल में भी जानते हैं। यह युक्त चित्त वाले पुरुष मुझे जानते अर्थात प्राप्त हो जाते हैं। ऐसे गीता में 7वें अध्याय में ज्ञान विज्ञान योगो नाम से कहा गया है।